ओम श्री गणेशाय नमः। श्री भास्कराष्टकम्। श्री पद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रविन्दशुरवन्दितपाद्मपद्मम् नीरेज शम्भो मुकुन्द शिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्तण्डमीशमखिलात्मकमंसमुन्तं आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयामि। सप्ताश्वं भ्रमणिमाश्रितपारिजातं जाम्बूनदादावमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणादिमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतं सागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वा श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणं प्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदीश्वरमाश्रयामि। ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कलात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकामाश्रयामि। सृष्टस्ति प्रलयकारणमीश्वरं च दृष्टिपदं परं तुष्टिदमाश्रितनामम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं भृगपतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनरेतसमग्रिगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनरसिंहं कविपालकामाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासै दीर्घायुरतर्बलवीरसुतादिकानि। श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रविन्दशुरवन्दितपाद्मपद्मम् नीरेज शम्भो मुकुन्द शिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्तण्डमीशमखिलात्मकमंसमुन्तं आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयामि। सप्ताश्वं भ्रमणिमाश्रितपारिजातं जाम्बूनदादावमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणादिमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतं सागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वा श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणं प्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदीश्वरमाश्रयामि। ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कलात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकामाश्रयामि। सृष्टस्ति प्रलयकारणमीश्वरं च दृष्टिपदं परं तुष्टिदमाश्रितनामम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं भृगपतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनरेतसमग्रिगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनरसिंहं कविपालकामाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं
यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्त कृपा विलासै दीर्घायुरतर्बलवीरसुतादिकानि श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रविन्दशुरवन्दितपाद्मपद्मम् नीरेज शम्भो मुकुन्द शिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि मार्तण्डमीशमखिलात्मकमंसमुन्तम् आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयामि सप्ताश्वं भ्रमणिमाश्रितपारिजातं जाम्बूनदादावमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणादिमाश्रयामि पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतं सागरतारकं च हंसात्मकं निगमवेद्यं हस्करं त्वा श्रीभास्करं कमलबान्धवमाश्रयामि प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणं प्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदीश्वरमाश्रयामि ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कलात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकामाश्रयामि सृष्टस्ति प्रलयकारणमीश्वरं च दृष्टिपदं परं तुष्टिदमाश्रितनामम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं भृगपतीश्वरमाश्रयामि आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनरेतसमग्रिगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनरसिंहं कविपालकामाश्रयामि श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्त कृपा विलासै दीर्घायुरतर्बलवीरसुतादिकानि श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रविन्दशुरवन्दितपाद्मपद्मम् नीरेज शम्भो मुकुन्द शिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि मार्तण्डमीशमखिलात्मकमंसमुन्तम् आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयामि सप्ताश्वं भ्रमणिमाश्रितपारिजातं जाम्बूनदादावमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणादिमाश्रयामि पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतं सागरतारकं च हंसात्मकं निगमवेद्यं हस्करं त्वा श्रीभास्करं कमलबान्धवमाश्रयामि प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणं प्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदीश्वरमाश्रयामि ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कलात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकामाश्रयामि सृष्टस्ति प्रलयकारणमीश्वरं च दृष्टिपदं परं तुष्टिदमाश्रितनामम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं भृगपतीश्वरमाश्रयामि आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनरेतसमग्रिगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं
लक्ष्मी नरसिंहं कविपालकामाश्रयामि श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासै दीर्घायुरतर्बलवीरसुतादिकानि श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रविन्दशुरवन्दितपाद्मपद्मं नीरेज शम्भो मुकुन्द शिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि मार्तण्डमीशमखिलात्मकमंसमुन्तं आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयामि सप्ताश्वं भ्रमणिमाश्रितपारिजातं जाम्बूनदादावमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणादिमाश्रयामि पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतं सागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वा श्रीभास्करं कमलबान्धवमाश्रयामि प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणं प्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदीश्वरमाश्रयामि ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कलात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकामाश्रयामि सृष्टस्थिप्रलयकारणमीश्वरं च दृष्टिपदं परं तुष्टिदमाश्रितनामम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं भृगपतीश्वरमाश्रयामि आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनरेतसमग्रिगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनरसिंहं कविपालकामाश्रयामि श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासै दीर्घायुरतर्बलवीरसुतादिकानि श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रविन्दशुरवन्दितपाद्मपद्मं नीरेज शम्भो मुकुन्द शिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि मार्तण्डमीशमखिलात्मकमंसमुन्तं आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयामि सप्ताश्वं भ्रमणिमाश्रितपारिजातं जाम्बूनदादावमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणादिमाश्रयामि पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतं सागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वा श्रीभास्करं कमलबान्धवमाश्रयामि प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणं प्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदीश्वरमाश्रयामि ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कलात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकामाश्रयामि सृष्टस्थिप्रलयकारणमीश्वरं च दृष्टिपदं परं तुष्टिदमाश्रितनामम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं भृगपतीश्वरमाश्रयामि आदित्यमार्तजनरक्षकमव्ययं च
छायाधवं कनरेत समग्रिगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनरसिंहं कविपालकामाश्रयामि श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासै दीर्घायुरतर्बलवीरसुतादिकानि श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रविन्दशुरवन्दितपाद्मपद्मं नीरेज शम्भो मुकुन्द शिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि मार्तण्डमीशमखिलात्मकमंसमुन्तं आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयामि सप्ताश्वं भ्रमणिमाश्रितपारिजातं जाम्बूनदादावमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणादिमाश्रयामि पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतं सागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वा श्रीभास्करं कमलबान्धवमाश्रयामि प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणं प्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदीश्वरमाश्रयामि ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कलात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकामाश्रयामि सृष्टस्ति प्रलयकारणमीश्वरं च दृष्टिपदं परं तुष्टिदमाश्रितनामम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं भृगपतीश्वरमाश्रयामि आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनरेत समग्रिगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनरसिंहं कविपालकामाश्रयामि श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासै दीर्घायुरतर्बलवीरसुतादिकानि श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रविन्दशुरवन्दितपाद्मपद्मं नीरेज शम्भो मुकुन्द शिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि मार्तण्डमीशमखिलात्मकमंसमुन्तं आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयामि सप्ताश्वं भ्रमणिमाश्रितपारिजातं जाम्बूनदादावमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणादिमाश्रयामि पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतं सागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वा श्रीभास्करं कमलबान्धवमाश्रयामि प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणं प्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदीश्वरमाश्रयामि ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कलात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकामाश्रयामि सृष्टस्ति प्रलयकारणमीश्वरं च दृष्टिपदं परं तुष्टिदमाश्रितनामम् इष्टार्थदं सकलकष्टनिवारकं च
श्रीभास्करं भृगपतीश्वरमाश्रयामि आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनरेतसमग्रिगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनरसिंहं कविपालकामाश्रयामि श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासै दीर्घायुरतर्बलवीरसुतादिकानि श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रविन्दशुरवन्दितपाद्मपद्मं नीरेशम्भो मुकुन्द शिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि मार्तण्डमीशमखिलात्मकमंसमुन्तं आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयामि सप्ताश्वं भ्रमणिमाश्रितपारिजातं जाम्बूनदादावमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणादिमाश्रयामि पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतं सागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वा श्रीभास्करं कमलबान्धवमाश्रयामि प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणं प्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदीश्वरमाश्रयामि ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कलात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकामाश्रयामि सृष्टस्ति प्रलयकारणमीश्वरं च दृष्टिपदं परं तुष्टिदमाश्रितनामम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं भृगपतीश्वरमाश्रयामि आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनरेतसमग्रिगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनरसिंहं कविपालकामाश्रयामि श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासै दीर्घायुरतर्बलवीरसुतादिकानि श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रविन्दशुरवन्दितपाद्मपद्मं नीरेशम्भो मुकुन्द शिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि मार्तण्डमीशमखिलात्मकमंसमुन्तं आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयामि सप्ताश्वं भ्रमणिमाश्रितपारिजातं जाम्बूनदादावमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणादिमाश्रयामि पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतं सागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वा श्रीभास्करं कमलबान्धवमाश्रयामि प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणं प्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदीश्वरमाश्रयामि ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कलात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकामाश्रयामि सृष्टस्ति प्रलयकारणमीश्वरं च
दृष्टिपदं परं तुष्टिदमाश्रितनामम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं भृगपतीश्वरमाश्रयामि आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनरेतसमग्रिगर्भम् सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनरसिंहं कविपालकामाश्रयामि श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासै दीर्घायुरतर्बलवीरसुतादिकानि श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रविन्दशुरवन्दितपाद्मपद्मं नीरेशम्भो मुकुन्द शिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि मार्तण्डमीशमखिलात्मकमंसमुन्तं आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयामि सप्ताश्वं भ्रमणिमाश्रितपारिजातं जाम्बूनदादावमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणादिमाश्रयामि पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतं सागरतारकं च हंसात्मकं निगमवेद्यं हस्करं त्वा श्रीभास्करं कमलबान्धवमाश्रयामि प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणं प्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदीश्वरमाश्रयामि ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कलात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि सृष्टस्ति प्रलयकारणमीश्वरं च दृष्टिपदं परं तुष्टिदमाश्रितनामम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं भृगपतीश्वरमाश्रयामि आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनरेतसमग्रिगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनरसिंहं कविपालकामाश्रयामि श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासै दीर्घायुरतर्बलवीरसुतादिकानि श्रीभास्कराष्टकं सम्पूर्णम्। ॐ आदित्याय नमः।